मध्यप्रदेशे डॉक्टर मोहन यादवः अद्य गृह्णीयात् राज्यस्य मुख्यमन्त्रिपदार्थं शपथवचनम्। भोपालस्य आरक्षिपदसञ्चलनप्राङ्गणे जायमाने शपथग्रहणसमारोहे प्रधानमन्त्रिणः नरेन्द्रमोदिनः, गृहमन्त्रिणः अमितशाहस्य अथ दलाध्यक्षस्य जेपी नड्डा इत्येतस्य अपि स्यात् उपस्थितिः। अपरत्र छत्तीसगढ़ राज्ये विष्णुदेव सायः अद्य सायं गृह्णीयात् मुख्यमन्त्रिपदार्थं शपथम्। मुख्यमन्त्रिणं समेत्य द्वौ उपमुख्यमन्त्रिणौ अथ अन्ये केचन मन्त्रिणः अपि स्वीकुर्युः सम्बद्ध शपथवचांसि। रायपुरे आयोज्यमाने शपथग्रहणसमारोहे प्रधानमन्त्रिणं गृहमन्त्रिणं समेत्य अनेके शीर्षस्तरीय नेतारः भवेयुः उपस्थिताः। संसदः शीतकालिके सत्रे अद्य सदनद्वये महत्वपूर्ण विधायि कार्याणि सूचीबद्धानि। लोकसभायाम् ऐषमः वस्तुसेवाकर संशोधन विधेयकम् अथ प्रैषकार्यालयीय संशोधन विधेयकं च ऐषमः सदने प्रस्तुते स्याताम्। अपरत्र उच्चसदने ऐषमः केन्द्रीय विश्वविद्यालय संशोधन विधेयकमपि स्यात् प्रस्तुतम्। संसदि जातस्य आतङ्क्याक्रमणस्य अद्य 22 वर्षपूर्तिः। एकाधिक-द्विसहस्रतमाब्दे तावत् एतस्मिन्नेव दिनाङ्के विश्वस्य सर्वतः बृहति मन्दिरे जातमासीत् कुत्सितम् आतङ्क्याक्रमणं, यत् असफलं कृतवन्तः आसन् वीरसैनिकाः। दक्षिणाफ्रिकायां जायमानायाः 20-20 श्रृङ्खलायाः द्वितीयस्पर्धायां भारतं दक्षिणाफ्रिका विरुद्धं पराजयं सम्मुखीकृतवत्। 5 धावनाङ्कैः तावत् भारतम् अभवत् विशेषनियमपुरस्सरं पराजितम्। अथ दिल्ल्यां जायमानासु खेलो इंडिया पैरा गेम्स इत्येतासु क्रीडासु क्रीडकानां सम्यक् प्रदर्शनं जायमानम्। अद्य एथलेटिक्स लक्ष्यवेधादि स्पर्धासु दिव्याङ्गक्रीडकाः कुर्युः स्व-स्व-विशेष प्रदर्शनम्। अभिवादे, अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। मध्यप्रदेशे भाजपादलस्य विधायकदलनेतृत्वेन चितः डॉक्टर मोहन यादवः अद्य राज्यस्य मुख्यमन्त्रिपदस्य शपथवचनं गृह्णीयात्। शपथग्रहणसमारोहः भोपालस्य पदसञ्चलनप्राङ्गणे जायेत। एतमतिरिच्य उपमुख्यमन्त्रिपदाय द्वौ अन्ये मन्त्रिणः शपथं तत्र स्वीकुर्युः। विधायकदलोपवेशने राजेन्द्र शुक्लः, जगदीश देवड़ा इत्यसौ च उपमुख्यमन्त्रिपदाय चितौ। शपथग्रहणसमारोहे प्रधानमन्त्री नरेन्द्र मोदी, गृहमन्त्री अमितशाहः, दलस्य राष्ट्रीयाध्यक्षः जेपी नड्डाः अथ अन्ये अनेके गणमान्याः उपस्थिताः भवेयुः। एतस्मिन् समारोहे तावत् प्राङ्गणे प्रायः 200 जनानाम् उपवेशनव्यवस्था विहिता अस्ति। छत्तीसगढ़ राज्ये विष्णुदेव सायः अद्य मुख्यमन्त्रित्वेन शपथं सायं गृह्णीयात्। राजधान्यां रायपुरे आरक्षिपदसञ्चलनप्राङ्गणे शपथग्रहणसमारोहः आयोज्येत। अत्रान्तरे मुख्यमन्त्रिणा सह अन्यम् उपमुख्यमन्त्रिद्वयम् अथ अनेके मन्त्रिणः अपि शपथवचनानि स्वीकुर्युः। अवधेयास्पदमस्ति एतद् यत् भाजपा विधायकदलस्य उपवेशने नियतमासीत् यत् विजय शर्मा, अरुण सावः च उपमुख्यमन्त्रित्वेन शपथं गृह्णीयाताम्। एतस्मिन् शपथग्रहणसमारोहे प्रधानमन्त्री नरेन्द्र मोदी, गृहमन्त्री अमितशाहः, भाजपादलाध्यक्षः जेपी नड्डाः अथ अनेके वरिष्ठाः नेतारः अपि सम्मिलिताः भवेयुः। तत्र तावत् शपथग्रहणसमारोहायोजनाय सज्जताः अन्तिमरूपत्वं प्राप्नुवन्ति। लोकसभायां वित्तमन्त्रिपदासीना निर्मला सीतारमणवर्या अद्य ऐषमः केन्द्रीय वस्तुसेवाकर संशोधन विधेयकम् अथ ऐषमः अस्थायीकरसङ्ग्रह विधेयकं लोकसभायाम् उपस्थापयेत्। एतदतिरिच्य सञ्चारमन्त्री अश्विनी वैष्णवः ऐषमः प्रैषपत्रकार्यालय संशोधन विधेयकं चर्चायाः अनन्तरं सदने
अभ्युपगमनार्थम् उपस्थापयेत्। अवधेयास्पदमस्ति यत् राज्यसभया एतत् विधेयकं प्रागेव पारितम् आसीत्। तावत् राज्यसभायां विधिमन्त्री अर्जुनराम मेघवालः ऐषमः निरसन संशोधन विधेयकं चर्चार्थम् अभ्युपगमनाय च प्रस्तुयात्। युगपदेव शिक्षामन्त्री धर्मेन्द्र प्रधानः ऐषमः केन्द्रीय विश्वविद्यालय संशोधन विधेयकं सदने चर्चायाः अनन्तरम् अनुमोदनार्थं प्रस्तावं विदध्यात्। तावत् लोकसभया एतत् विधेयकं पूर्वमेव पारितम् आसीत्। संसद आलक्ष्य दुरापादितस्य आतंकवाद्याक्रमणस्य अद्य 22 वर्षपूर्तिः अस्ति। 22 वर्षेभ्यः पूर्वम् अर्थात् 2001 डिसेम्बर मासिके 13 दिनाङ्के जगतः बृहत्तमलोकतन्त्रस्य मन्दिरे संसद भवने आतङ्किभिः आक्रमणं दुरापादितम् आसीत्। यद्यपि भारतीयसैनिकाः स्वीय साहसबलेन आतङ्कवादिनाम् एतत् आक्रमणम् असफलं कृतवन्तः आसन्। अत्रान्तरे अनेके सुरक्षाकर्मिणः वीरतां गताः अपि। अद्य सकलः अपि देशः मातुः भारतस्य तेभ्यः वीरेभ्यः नमनाञ्जलिं प्रस्तौति। CBSE अर्थात् केन्द्रीय माध्यमिक शिक्षा परिषदा 10वी 12वी कक्षयोः 24-द्विसहस्रतमाब्दाय दिनाङ्क घोषणां कृता। परिषद फरवरी मासस्य 15 दिनाङ्कात् एप्रिल मासस्य 2 दिनाङ्कं यावत् इमाः परीक्षाः आयोजयिष्यति। 10वी कक्षायाः परीक्षाः फेब्रुवरी मासस्य 15 दिनाङ्कात् आरभ्य मार्च मासस्य 13 दिनाङ्कं यावत् सम्पत्स्यन्ते। अथापि 12 कक्षायाः परीक्षाः फेब्रुवरी मासस्य 15 दिनाङ्कात् आरभ्य एप्रिल मासस्य 2 दिनाङ्कं यावत् सम्पत्स्यन्ते। अनयोः कक्षयोः प्रायोगिकपरीक्षाः जनवरी मासारम्भात् भविष्यन्ति। परीक्षायै पञ्जीकृत परीक्षार्थिनः अन्तर्जालपुटकात् cbse.gov.in इत्यस्मात् दिनाङ्कसूचीं प्राप्तुं शक्नुवन्ति। 70-300तमम् अनुच्छेदमाश्रित्य उच्चतमन्यायालयस्य ऐतिहासिकनिर्णये सति प्रधानमन्त्री नरेन्द्र मोदी वार्तापत्रार्थं लेखमेकं स्वकीयं प्रकाशितवान्। तेन अत्र लेखे सविस्तरं मानवीयपक्षाः सर्वसम्मुखीकृताः। तेन लिखितं यत् जीवनस्य प्रारम्भिककालादेव जम्मूकश्मीरान्दोलनेन सह सम्बन्धस्थापनाय मया अवसरः लब्धः। सः जम्मूकश्मीरक्षेत्रं राजनीतिप्रकरणारम्भात् न अवगतवान्, अपि तु समाजस्य आकाङ्क्षापूर्तिः इत्येव तस्य मतिः आसीत्। प्रधानमन्त्रिणा तावत् लिखितं यत् उच्चतमन्यायालयः डिसेम्बर मासस्य 11 दिनाङ्कस्य स्वकीयेन निर्णयेन एकं भारतं श्रेष्ठं भारतम् इत्येतस्य भावनां सुदृढाम् अकरोत्। एतेन वयं स्मारिताः यत् एकतायै सुशासनाय च ऐक्यप्रतिबद्धता एव अस्माकं परिज्ञानमस्ति इति। केन्द्रीय मन्त्री प्रह्लाद जोशी इत्यसौ तावत् प्रधानमन्त्रिणः ह्यस्तन प्रकाशितं 70-300तमस्य अनुच्छेदनिरसन विरुद्धम् उच्चतमन्यायालयीयनिर्णयम् अङ्गीकृत्य आलेख्य विज्ञापितवान् यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः आलेखस्य एतस्य विविधासु भाषासु अनुवादाः भवेयुः इति। सहैव तेन आलेखमेतं सर्वे पठन्तु इत्यपि अध्यर्थितम्। प्रधानमंत्री जी ने जो बोला है वो बहुत बढ़िया उन्होंने लिखा है। मैं सबसे निवेदन करता हूँ तो अलग अलग भाषा में भी ट्रांसलेट होगा, उसका भाषांतर होगा, उसका सब लोग पढ़ना चाहिए। जो कश्मीर में जो बदलाव हो रहा है उसमें प्रधानमंत्री जी बहुत कम शब्दों में उन्होंने बहुत अच्छी तरह से उसको लोगों के सामने रखने का प्रयास किया। राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मुवर्यायाः उत्तरप्रदेशयात्रायाः ह्यः अन्तिमः दिवसः आसीत्। सा लखनऊ स्थितस्य IIIT इत्येतस्य संस्थानस्य द्वितीयदीक्षान्तसमारोहे मुख्यातिथित्वेन उपस्थिता अभवत्। कार्यक्रमे तया सह राज्यपालपदासीना आनन्दीबेन पटेलः, मुख्यमन्त्री च योगी आदित्यनाथः अपि उपस्थितौ दरीदृष्टौ। स्वसम्बोधने तया उक्तं यत् एतस्य संस्थानस्य मुख्यमुद्देश्यं मानवतासेवा अस्ति, यदर्थम् अत्र स्थितानाम् अधिकारिणां नूनं प्रशंसा करणीया इति। केरलराज्यस्य राज्यपालम् आरिफ मोहम्मद खान इत्येतं विरुध्य SFI इत्येतस्य दलस्य 17 प्रदर्शनकारिणः विरुध्य प्रकरणम् एकं सम्मुखमागतम्। एतस्मिन् प्रकरणे केरलस्य राज्यपालः उक्तवान् यत् मुख्यमन्त्रिणः पिनराई विजयन् इत्यस्य निर्देशे इमे कार्यकर्तारः कार्यं कुर्वन्ति इति।
आयकर विभागेन ओडिशा झारखंड राज्ययोः कांग्रेस दलस्य राज्यसभा सांसदेन धीरज साहू इत्येतेन सम्बद्धस्थानेभ्यः अधुना यावत् 1,50,300 कोटिरूप्यकात्मकः धनराशिः सङ्गृहीतः अस्ति। आयकर विभागस्य एतत् सहसान्वीक्षणाभियानं धीरजस्य रांची स्थिताश्रयेषु प्रवर्तते। अथापि बलाङ्गीरे अभियानमेतत् पूर्णम् अभवत्। सूत्रैः स्पष्टं यत् समस्तान्वीक्षणसमितिषु अनया समित्या देशे एकस्मिन् अन्वीक्षणावधौ सर्वाधिकं सङ्ग्रहणं कृतम्। आधिकारिकसूत्राणि कथयन्ति यत् ओडिशा स्थितं बौद्ध डिस्टिलरी प्राइवेट लिमिटेड इत्येतत् अन्यदपि च विरुध्य आयकर विभागस्य अधिगृहीतराशेः पञ्चमदिनस्य गणनायाम् 1,50,300 कोटिरूप्यकाणि प्राप्तानि इति। केन्द्रीय मन्त्री किरेन रिजिजुः एकस्मिन् वार्ताहरसम्मेलने कांग्रेसदलम् आलक्ष्य वाक्प्रहारं कृतवान्। सः उक्तवान् यत् कांग्रेसदलेन देशे भ्रष्टाचारः सङ्क्रामितः इति। किरण रिजिजुः एकस्मिन् वार्ताहरसम्मेलने कांग्रेसदलम् आलक्ष्य वाक्प्रहारं कृतवान्। तेन भ्रष्टाचारः कांग्रेसदलेन सङ्क्रामितः इति पुनरपि उक्तम्। संयुक्तराष्ट्रमहासभया गाजा इत्यत्र तत्कालयुद्धविरामस्य प्रस्तावः पारितः। संयुक्तराष्ट्रस्य सर्वेषु 93,100 सदस्यराष्ट्रेषु प्रस्तावपक्षे 53,100 संख्याकं मतदानं जातं, येषु भारतम् अपि सम्मिलितम् आसीत्। संयुक्तराज्यामेरिका इस्रायेलदेशौ समेत्य 10 देशाः विरोधे मतदानं कृतवन्तः। अथ 23 देशाः मतदानं न कृतवन्तः। महासभायां मतदानं वैश्विकशान्तिसुरक्षाभ्यां दायित्वस्य सुरक्षापरिषदः मुहुर्मुहुः आह्वाने विफले सति अभवत्। शुक्रवासरे इस्रायेलदेशस्य सर्वाधिक शक्तिशाली सहयोगी अथापि सुरक्षापरिषदः 5 स्थायिसदस्येषु एकतमः संयुक्तराज्यामेरिकादेशः युद्धविरामाय वीटो इत्याख्यायाः विशेषप्रावधानपरायाः शक्तेः प्रयोगं कृतवान्। तमिलनाडुराज्ये अतिवृष्टिवशात् जातहानेः समीक्षणार्थं केन्द्रस्य एकं दलं तत्र प्राप्तम् आसीत्। राष्ट्रियापदा प्रबन्धनप्राधिकरणस्य NDMA इत्येतस्य कुणालसत्यार्थिनः नेतृत्ववता 6 सदस्यीयेन केन्द्रीयदलेन ह्यः चेन्नईस्थिते राज्यसचिवालये तमिलनाडोः मुख्यसचिवेन शिवदासमीना इत्येतेन सह उपवेशनं विहितम्। एतस्मिन् उपवेशने राजस्व वित्त परिवहन राजमार्गारक्षिविभागानां सचिवाः अन्ये वरिष्ठाधिकारिणः च सम्मिलिताः अभवन्। राज्ये वर्षाप्रभावितेषु क्षेत्रेषु हानेः समाकलनाय एतद्दलं 2 भागयोः विभाजितमासीत्। एकम् उत्तरवर्ति चेन्नईनगरं, मध्यवर्ति चेन्नईनगरम्, अवाडी, तिरुवल्लूर इत्येतौ च जनपदौ आश्रित्य आकलनं करिष्यति। द्वितीयं च दलं दक्षिणवर्ति चेन्नई, चेङ्गलपट्टु, काञ्चीपुरम् इत्येतेषाम् आकलनं विधास्यति। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।